भाषायाम्। अतः यद्यपि अस्माकं संस्कृति संरक्षिता भविष्यति चेत् अस्माकं सर्वं संरक्षितं भविष्यति। अस्माकं संस्कृते सर्वं निहितमस्ति। अस्माकं सुश्रुतस्य सुश्रुतसंहिता, चरकस्य चरकसंहिता, पाणिनेः व्याकरणशास्त्रं, भरद्वाजस्य भारद्वाज विमानशास्त्रम्। अर्थात् यत्किमपि भवतु तत्र शोधकार्यं केन कृतम् इति प्रश्नः, तत्र शोधकार्यं वैदेशिकैः कृतं, न तु अस्माभिः भारतीयैः। अतः अस्माभिः इयम् अवधानं तत्र देयम्, अस्माभिः इदम् अवधानं तत्र देयम्। किम् अवधानं तत्र देयम्? शोधाभिधानं तत्र देयम्, शोधाभिधानं तत्र देयम्। अन्ततो गत्वा इदमेव वक्तुम् ईहे, संस्कृतेन सुसम्पन्नं भारतं भारतमुच्यते, संस्कृतेन सुसम्पन्नं भारतं भारतमुच्यते, संस्कृतेन विना देशस्तु, संस्कृतेन विना देशस्तु केवलम् इंडिया उच्यते, केवलम् इंडिया उच्यते इत्युक्तत्वात् विरम्यते मया।